अथ 27 सर्गः। एवमुक्ता तु वैदेही प्रियार्हा प्रियवादिनी प्रणयादेव संक्रुद्धा भर्तारमिदमब्रवीत्। किमिदम् भाषसे रामवाक्यम् लघुतया ध्रुवम् त्वया यदपहास्यम् मे श्रुत्वा नरवरोत्तमा। वीराणाम् राजपुत्राणाम् शस्त्रास्त्रविदुषा नृपा अनर्हमयशस्यम् च न श्रोतव्यम् त्वयेरितम्। आर्यपुत्रपिता माता भ्राता पुत्रस्तथा स्नुषा स्वानि पुण्यानि भुञ्जाना स्वम् स्वम् भाग्यमुपासते। भर्तुर्भाग्यम् तु नार्येका प्राप्नोति पुरुषऋषभा। अतश्चैवाहमादिष्टा वने वस्तव्यमित्यपि न पिता नात्मजो वात्मा न माता न सखी जनः। इह प्रेत्य च नारीणाम् पतिरेको गतिः सदा। यदि त्वम् प्रस्थितो दुर्गम् वनमद्यैव राघव अग्रतस्ते गमिष्यामि मृद्गन्ती कुशकण्टकान्। ईर्ष्याम् रोषम् बहिष्कृत्य भुक्तशेषमिवोदकम् नय माम् वीरविस्रब्धः पापम् मयि न विद्यते। प्रासादाग्रे विमानैर्वा वैहाय सगतेन वा सर्वावस्थागता भर्तुः पादच्छाया विशिष्यते। अनुशिष्टास्मि मात्रा च पित्रा च विविधाश्रयम् नास्मि सम्प्रति वक्तव्या वर्तितव्यम् यथा मया। अहम् दुर्गम् गमिष्यामि वनम् पुरुषवर्जितम् नानामृगगणाकीर्णम् शार्दूलगणसेवितम्। सुखम् वने निवत्स्यामि यथैव भवने पितुः अचिन्तयन्ती त्रीन् लोकांश्चिन्तयन्ती पतिव्रतम्। शुश्रूषमाणा ते नित्यम् नियता ब्रह्मचारिणी सहरंस्ये त्वया वीरवनेषु मधुगन्धिषु। त्वम् हि कर्तुम् वने शक्तो रामसम्परिपालनम् अन्यस्यापि जनस्येह किम् पुनर्मम मानदा। साहम् त्वया गमिष्यामि वनमद्य न संशयः नाहम् शक्या महाभागनिवर्तयितुमुद्यता। फलमूलाशना नित्यम् भविष्यामि न संशयः न ते दुःखम् करिष्यामि निवसन्ती त्वया सदा। अग्रतस्ते गमिष्यामि भोक्ष्ये भुक्तवति त्वयि इच्छामि परतः शैलान् पल्वलानि सरांसि च। द्रष्टुम् सर्वत्र निर्भीता त्वया नाथेन धीमता। हंसकारण्डवाकीर्णाः पद्मिनीः साधु पुष्पिताः इच्छेयम् सुखिनी द्रष्टुम् त्वया वीरेण सङ्गता। अभिषेकम् करिष्यामि तासु नित्यमनुव्रता सह त्वया विशालाक्षरंस्ये परमनन्दिनी। एवम् वर्षसहस्राणि शतम् वापि त्वया सह व्यतिक्रमम् न वेत्स्यामि स्वर्गोऽपि हि न मे मतः। स्वर्गेऽपि च विना वासो भविता यदि राघव त्वया विना नरव्याघ्रणाहम् तदपि रोचये। अहम् गमिष्यामि वनम् सुदुर्गमम् मृगायुतम् वानरवारणैश्च। वने निवत्स्यामि यथा पितुर्गृहे तवैव पादावुपगृह्य सम्मता। अनन्यभावामनुरक्तचेतसम् त्वया वियुक्ताम् मरणाय निश्चिता। नयस्व माम् साधु कुरुष्व याचनाम् नातो मया ते गुरुता भविष्यति। तथा ब्रुवाणामपि धर्मवत्सलान्न च स्म सीतान् नृवरो निनीशति। उवाच चैनाम् बहु सन्निवर्तने वने निवासस्य च दुःखिताम् प्रति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 27 सर्गः।